श्री गणेशाय नमः। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्री सद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीतयो हिरण्याक्षं विश्वकण्टक राक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्री सद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीतयो हिरण्याक्षं विश्वकण्टक राक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्री सद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणम्। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणम्। अवधीतयो हिरण्याक्षं विश्वकण्टक राक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणम्। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणम्। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणम्। सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वाराहरूपिणम्। चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वाराहरूपिणम्। तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्री सद्गुरुं हितं विष्णुं
वन्दे वाराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधूतो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वराहरूपिणम् नेति नेति श्रुतिभृते यस्य रूपं विनिर्णयन् परब्रह्म हितं विष्णुं वन्दे वराहरूपिणम् तत्त्वमसीति वक्तार महावीरभूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधूतो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वराहरूपिणम् नेति नेति श्रुतिभृते यस्य रूपं विनिर्णयन् परब्रह्म हितं विष्णुं वन्दे वराहरूपिणम् तत्त्वमसीति वक्तार महावीरभूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधूतो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वराहरूपिणम् नेति नेति श्रुतिभृते यस्य रूपं विनिर्णयन् परब्रह्म हितं विष्णुं वन्दे वराहरूपिणम् तत्त्वमसीति वक्तार महावीरभूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधूतो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं
जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वराहरूपिणम् नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वराहरूपिणम् तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधीतयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वराहरूपिणम् नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वराहरूपिणम् तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधीतयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वराहरूपिणम् नेति नेति श्रुतिभृते यस्य रूपं विनिन्यन् परब्रह्म हितं विष्णुं वन्दे वराहरूपिणम् तत्त्वमसीति वक्तार माविर्भूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वराहरूपिणम् रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वराहरूपिणम् अवधीतयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वराहरूपिणम् धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वराहरूपिणम् अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वराहरूपिणम् सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वराहरूपिणम् चिदानन्दघनं शुद्धं
विश्वमङ्गलकारकं मोक्षहेतुं हितं विष्णुं वन्दे वाराहरूपिणं। नेति नेति श्रुतिभृते यस्य रूपं विनिर्णयन् परब्रह्म हितं विष्णुं वन्दे वाराहरूपिणं। तत्त्वमसीति वक्तार महावीरभूतं जगत्पतिं श्रीसद्गुरुं हितं विष्णुं वन्दे वाराहरूपिणं। रसातलगतां भूमिं गजः कमलिनीमिव उद्धारहितं विष्णुं वन्दे वाराहरूपिणं। अवधीतयो हिरण्याक्षं विश्वकण्टकराक्षसं विश्वपालहितं विष्णुं वन्दे वाराहरूपिणं। धर्मोद्धारवतारोऽयं सज्जनावनहेतुकं जगत्पतिं हितं विष्णुं वन्दे वाराहरूपिणं। अत्यन्तकरुणासान्द्रं जगदुद्धारकं परं भवतारं हितं विष्णुं वन्दे वाराहरूपिणं। सदैवाक्लिष्टकर्माणं जगत्स्थितिहेतवे भवनोकां हितं विष्णुं वन्दे वाराहरूपिणं।